लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीं मगामि यस्यां हिरण्यं विन्धेयं कामस्वं पुरुषाणः अष्टपूर्वाणमध्यागमनिकालभवति श्रियं देवी उपक्वये श्रीर्मा देवी दुर्गा कान्धोऽस्मिनागण्यप्रकाराभार्तादिवन्दे नृत्ता नर्पयन्ते पद्मे सिता पद्मवर्णान्ता विहोपक्वये श्रियो चन्द्राम्बरवातामिन्द्रियं लोके देवदुष्टां दारा तां पद्मिनी वेङ्कटमहपद्ये लक्ष्मीर्मेनश्चानोणे तस्य वराणपदानन्दो मायान्दर अयाज्ञभाग्या लक्ष्मेः उपैतुर्नामकीर्तिश्रवणादः प्रादुर्भूतोऽस्मिन् कीर्तिमुद्रिमुदातमे सुप्तिभाजामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अवोधमसवधिर्यादवान्मदमेवहाद गन्धद्वारान्द्रादश्चान्तकृष्णाङ्ग्रीषणे ईश्वरीं सर्वभूतानां दामिहोपक्वये श्रियम् मनसः काममागो धर्मासत्यपसीमहे पदोरागं रोगमन्यस्महे श्रीसहितांशः अर्धमेण प्रजाभूतामयि सम्भवकर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपश्यदुलिकानि चिकीतमे गृहे निजदेवी मातरं श्रियं वासे मे कुले आद्यां कृष्णीं श्रीं वरनारीमालिनीं चन्द्रामण्ययीं लक्ष्मीं ध्यातवेदो ममावह आद्यां कृष्णीं श्रीं विमलावद्भवानीं चन्द्रामण्ययीं लक्ष्मीं ध्यातवेदो ममावह कामावह जातवेदो लक्ष्मीं मनोगामिनीः यस्यां हिरण्यं प्रबोधं कामोधाश्वस्वाहायं पद्मप्रिये पद्ममलतास्ते पद्मावये पद्मधराय दाक्षि विश्वप्रिये विष्णुमनोमूले वां महादेव्यै विद्महे विष्णुपतये धीमहि अन्नलक्ष्मी प्रचोदयात् यासा पद्मा गंभीरवर्तनाभिस्वरभरमिता सुकरवस्त्रोधरीया लक्ष्मी दिव्ये गजेन्द्रैर्मणिगणितैर्नाभिदाकुम्भै नित्यं सर्वमाङ्गल्ययुक्ता लक्ष्मीं जयसमुद्रातनयां श्रीरङ्गधामेश्वरे धात्रे भूतमस्रे वनितां लोकैकदीपाङ्गुरां श्रीमन्मङ्गलगद्धवर्णमेदङ्गाधः मां त्रैलोक्यब्रह्मणेन्द्रविदां देवकुन्दप्रिया लक्ष्मी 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 सरस्वती श्रीलक्ष्मी वरलक्ष्मी सर्वदा वराङ्कुशो वासुवेदमुद्राङ्गरेर्वन्दनीं कमलादनस्तां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते विद्महे विष्णुभक्त्यै धीमहि लक्ष्मी प्रचोदयात् महादेव्यै च विद्महे महाहारशक्त्यै धीमहि तन्नो चोडेश्वरी देवी प्रचोदयात् ओम भूमिर्भुवनाद्यो वर्णान्तरिक्षं महित्वा उपस्थिते देवशिवनादमन्नाध्यायाधते आयङ्गोः पुष्टेकमेवसनं मातरं मनः विदुरञ्च प्रयञ्जुवाः दिगं शब्दामिराजवाक्पदङ्गायुश्रियेः प्रत्यस्य वहद्युभिः अस्य प्राणादपानान्तरिक्षशिरोजनाः प्रत्यन्मयि तस्वाः यद्वा गुद्धपरो वपामञ्जना यतमध्यः कल्पमध्ये वस्तुतोऽपियानाः यत्येमन्यो व्रतस्य द्विमनदत्वसे आदित्या विश्वेः सर्वचतुर्वावृण्णाः मेदिनी देवी वसुन्धरा स्याद्धसुधा देवी वासगे ब्रह्मवज्रः पितॄणां स्तोत्रं चक्षुर्मणः देवी हिरण्यगर्भिणी देवी प्रचोदरे सदने सत्यायने सीता समुद्रवती सावित्री महादेवी मह्यङ्गे महोधरणे महोदतिष्ठतु शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी वायुमते जलशयने स्वयं धाराज सत्यन्तो वरवेदने गोपरितत्संज्ञाय विष्णुपत्नी महे देवी माधवी माधवप्रिया लक्ष्मी श्रीजयीं देवी मामक्षितवल्लभा धनुद्धराय विद्महे सर्वसिद्धिये धीमहि अन्नोद्धरा प्रचोदयात् मुहूर्तवेलं नमृतस्य गोपामस्य Thank you.
अस्याः देवदेवस्य श्रीविग्रहाण्डकोटि ब्रह्माण्डनायकं साक्षात् श्री महाकाली महालक्ष्मी महासरस्वती महाशक्ति स्वरूपिणी श्री चौडेश्वरी देवता आलयः द्वितीय वार्षिकोत्सवर्मणेः त्रिशूलस्थापकर्माङ्गिनाः सर्वजनाकृषत्यर्थीनाः जनाकृषन्तस्थापनकृष्य ध्रुवन्ते राजावरुणो ध्रुवन्तेनो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अस्याः आलयाः सर्ववास्तुपरिहारार्थं वास्तुस्थापनकृष्य वास्तुस्पदे प्रतिजानीयस्मान् सावेषाणमेव भवानः यत्ते महेर्दन्नोऽस्मन् एतद्धपदेशं चतुष्पदे वास्तु यन्त्रस्थापनेन कर्म करिष्ये यजमानशालयाः सर्वदोषा सर्वाविदाः दृष्टिदोषा दुष्टनारकोशपरिहारार्थिन नरकोशयन्त्रस्थापने कर्म करिष्येः ध्रुवन्ते राजावरुणो ध्रुवन्तेन बृहस्पतिः आलयाः अष्टाः इन्द्र अग्नेयमरुदुर्णवायुव्य कुबेर ईशान्याः अष्टदिग्बन्धनाः अष्टदिग्बन्धनस्थापनेन कर्म करिष्येः सावधानाः श्रीलक्ष्मीनारायण ध्यान सावधाना आलय धर्मजन्तीनाः शीतयन्त्रस्थापने कर्म करिष्येः ॐ महादेवी विद्महे महाशक्ति च धीमहि तन्नो चौडेश्वरी प्रचोदयात् आलयाः सर्वविधाः धन कनक वस्तुवाहनप्राप्तिनाः कुबेर यन्त्रस्थापने कर्म करिष्येः नमस्तेस्तु महामाये श्री पीठेश्वर पूजिते महालक्ष्मी नमोस्तुते कुबेर यन्त्रस्थापनेन कर्म करिष्येः मानु ताकंడి దీన్ని చూడండి ముహూర్తమేనం నా ఓం శక్తి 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 ఫస్ట్ వేసేనా మళ్ళీ మాల్ వేసే ఫస్ట్ దాన్ని బట్టి
ఉండాలి కదా టవల్ పైకి వేసుకోను గట్టి పీస్ పెట్టి ఓకే ఒక హాఫ్ ఇంచ్ అక్కడ మూల ఎక్కువ పోయి చెప్తాను పోయి నువ్వులన్న చుట్టుకో మళ్ళీ ఏమైనా సార్ ఉండదా ఇంట్లో ఉంది అయినా తెచ్చుకొని సాయంత్రం వస్తాను రేపు ఉంటుంది కదా మనం అంతే తెచ్చిన అవన్నీ ఇంట్లోనే ఇవన్నీ చేస్తే జనానికి ఎంటర్టైన్మెంట్ ఎంగేజింగ్ ఉంటుంది అందుకే ఎక్కువ పెట్టేయచ్చు ఓకే కానీ ఎందుకు చేస్తున్నాం అంటే అన్ని కథలు కంటండించకుండా ఈ పక్క కుర్చీలు పెడాలి